संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हम लृट लकार के बारे में जानकारी प्राप्त कर रहे थे। इस पाठ में उसी विषय का अनुवर्तन करेंगे। नमस्कारः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतन पाठे वयं लृट् लकारस्य विषये सम्यक् अभ्यासं कृतवन्तः। तत्रापि विशेषतया सरलानि वाक्यानि बहूनि उक्तवन्तः। यथा बालकः विद्यालयं गमिष्यति, सः क्रीडाङ्गणे क्रीडिष्यति, गृहं प्रति पुनः आगमिष्यति, चायं पास्यति, अनन्तरं गृहकार्यं करिष्यति। अथवा बालकः क्रीडति, बालकौ क्रीडतः इत्यादीनि यथा वर्तमानकाले सन्ति तथैव भविष्यत्काले बालकः क्रीडिष्यति, बालकौ क्रीडिष्यतः, बालकाः क्रीडिष्यन्ति। त्वं क्रीडिष्यसि, युवां क्रीडिष्यथः, यूयं क्रीडिष्यथ, अहं क्रीडिष्यामि, आवां क्रीडिष्यावः, वयं क्रीडिष्यामः इत्यादीनि वाक्यानि भवन्तः जानन्त्येव। इदानीम् अन्यम् एकम् अभ्यासं लृट् लकार विषये एव कुर्मः। भवतां साहाय्यार्थं फलकम् एकं स्थापयामि। आरंभे पिबति इति अस्ति। एतस्य लृट् रूपाणि पास्यति, पास्यतः, पास्यन्ति, पास्यसि, पास्यथः, पास्यथ, पास्यामि, पास्यावः, पास्यामः। वाक्यानि बालकः क्षीरं पास्यति एवमेव वाक्यानि भवन्ति। भवन्तः रचयितुं शक्नुवन्ति। द्वितीयं क्रियापदमस्ति पश्यति। एतस्य लृट् रूपाणि द्रक्ष्यति, द्रक्ष्यतः, द्रक्ष्यन्ति, द्रक्ष्यसि, द्रक्ष्यथः, द्रक्ष्यथ, द्रक्ष्यामि, द्रक्ष्यावः, द्रक्ष्यामः एवं रूपाणि भवन्ति। अग्रे नमति, नौस्यति, क्रीणाति, क्रेष्यति, जानाति, ज्ञास्यति, शृणोति, श्रोष्यति, पृच्छति, प्रक्ष्यति एवं रूपाणि भवन्ति। एतेषां वाक्यानि तु एवं भवन्ति। बालकः प्रश्नं प्रक्ष्यति, सा वस्त्रं नेष्यति, अहं चायं त्यक्ष्यामि, सः गृहं निर्मास्यति, अहं तत्कार्यं कर्तुं न शक्ष्यामि, एषा श्वः फलं ग्रहीष्यति, सा गृहकार्यं लेखिष्यति, एषा मार्गे मेलिष्यति। इदानीम् अन्यविधम् एकम् अभ्यासं कुर्मः। फलके उपरि अर्धं वाक्यं लिखितम् अस्ति। आवरणे त्रीणि रूपाणि सन्ति। तेषु एकं समीचीनम् अस्ति। तद् योजयित्वा पूर्णं वाक्यं वदन्तु। यथा श्वः वयं पाठशालां न गमिष्यामः। उत्तमम्। द्वितीयं वदामि। ग्रीष्मकाले आम्राणि फलिष्यन्ति। उत्तमम्। यूयं प्रश्नान् पृच्छथ, जनाः गीतं गास्यन्ति। इदानीं पञ्चमं वाक्यं भवान् वदतु। वसन्ते कोकिलौ पूजिष्यतः, भक्ताः पुराणं श्रोष्यन्ति। श्वः प्रातः त्वं कदा श्वः प्रातः त्वं कदा उत्थास्यसि? उत्तमम्।
अहं नेयदीपं नेष्यामि युवां कोलाहलं युवां कोलाहलं करिष्यतः ते उत्तराणि लेखिष्यन्ति बहु उत्तमम्। इदानीं वयम् एकं श्लोकं शृणुमः यत्र लृट् लकारस्य रूपाणि बहूनि सन्ति। रात्रिर्गमिष्यति भविष्यति सुप्रभातम् भास्वानुदेश्यति हसिष्यति पङ्कजश्रीः इत्थं विचिन्तयति कोशगते द्विरेफे हा हन्त हन्त नलिनीं गज उच्चहार रात्रिर्गमिष्यति भविष्यति सुप्रभातम् भास्वानुदेश्यति हसिष्यति पङ्कजश्रीः इत्थं विचिन्तयति कोशगते द्विरेफे हा हन्त हन्त नलिनीं गज उच्चहार। गमिष्यति भविष्यति उदेश्यति हसिष्यति इत्येवं बहूनि क्रियापदानि अत्र एतस्मिन् सुभाषिते प्रयुक्तानि सन्ति। अब आपने जो प्रसिद्ध श्लोक सुना, इसमें लृट् लकार के कई रूप उपयुक्त हैं। यह आप ध्यान से देखा होगा। एतावत् पर्यन्तं वयं लृट् लकारस्य विषये सम्यक् अभ्यासं कृतवन्तः। इदानीं लकारशृङ्खलायां विधिलिङ् लकारस्य अभ्यासं कुर्मः। इदानीं कानिचन वाक्यानि वदामि। भो बालका भवान् प्रतिदिनं पठेत्। रे मूर्खा भवान् कदापि अत्र न आगच्छेत्। बालका भवान् प्रतिदिनम् अभ्यासं कुर्यात्। हे गौरी भवती प्रतिदिनं सम्यक् क्रीडेत्। अत्र सर्वत्र विधौ वाक्यानि सन्ति। एतेषु वाक्येषु गच्छेत्, पठेत्, लिखेत्, कुर्यात् इत्यादि लिङ् लकार रूपाणि प्रयुक्तानि सन्ति। एतेषां विषये वयम् इतोपि सम्यक् अभ्यासं कुर्मः। भवतां सौलभ्याय इदानीम् अहं वाक्यद्वयं लिखामि। रमेशः पुस्तकं पठति, रमेशः पुस्तकं पठेत्। पठति अत्र पठ धातोः लट् लकारः अस्ति। पठेत् पठेत् इति विधिलिङ् लकाररूपम्। एवं लट् लकारस्य प्रथमपुरुष एकवचनस्य यदि किञ्चित् परिवर्तनं करोति तर्हि विधिलिङ् लकारस्य रूपं लभ्यते। एवमेव गच्छति गच्छेत्, वदति वदेत्, उपविशति उपविशेत् एवं रूपाणि भवन्ति। इदानीम् अहं लट् लकारस्य रूपाणि वदामि। भवन्तः मिलित्वा परिवर्त्य लिङ् रूपं वदन्तु। यथा आगच्छति आगच्छेत् एवं पठति लिखति गायति वदति उपविशति उत्तिष्ठति पिबति खादति परिवेशयति
पश्यति धारयति एवं बहु सुलभमस्ति विधिलिङ्ग् लकारस्य प्रथमपुरुष एकवचनस्य। एतेन क्रमेण वयं वाक्यानि अपि वक्तुं शक्नुमः। उदाहरणार्थं बालकः पुस्तकं पठेत्, रमेशः विज्ञानं लिखेत्। एतादृशानि वाक्यानि भवन्तः वदन्ति वा? भवती वदतु। भवती अत्र आगच्छेत्। भवान् पञ्चरोटिकाः खादेत्। भवान् गायत्री मन्त्रं जपेत्। भवान् प्रतिदिनं योगासनं कुर्यात्। भवान् वदतु। संस्कृतं विश्वभाषा भवेत्। माता वस्त्रं प्रक्षालयेत्। सः जलं पिबेत्। उत्तमम्। भवान् मोदकं खादेत्। भवती वदति वा? वदतु। भवान् क्रीडेत्। भवान् अधिकं दूरदर्शनं न पश्येत्। उत्तमम्। भवान् सुन्दरम् अक्षरं लिखेत्। उत्तमम्। भवान् मन्दिरं गच्छेत्। उत्तमम्। एवं वयं विधिलिङ्ग् वाक्यानि उक्तवन्तः। पठेत, लिखेत, वदेत आदि विधिलिंग लकार का रूप है। विधि, निमंत्रण आदि अर्थों में इस लकार का प्रयोग होता है। वयम् इदानीम् एकवचने वाक्यानि उक्तवन्तः। इतः परं बहुवचनवाक्यानि वदामः। यथा बालकः पुस्तकं पठति एकवचने, बालकाः पुस्तकं पठेयुः। भवतां सौलभ्याय लिखित्वा दर्शयामि। बालकः पुस्तकं पठेत्, बालकाः पुस्तकं पठेयुः। प्रथमं वाक्यम् एकवचने अस्ति, द्वितीयं वाक्यं बहुवचने अस्ति। पठेत् पठेयुः, लिखेत् लिखेयुः, गायेत् गायेयुः, उपविशेत् उपविशेयुः। एवं बहुवचनरूपाणि अपि अत्यन्तं सुलभानि एव। अहम् इदानीं लिङ्लकारस्य एकवचनरूपं वदामि। भवन्तः लिङ्लकारस्य बहुवचनरूपं वदन्तु। यथा अहं लिखेत् इति वदामि, भवन्तः लिखेयुः इति परिवर्त्य वदन्तु। पठेत् पिबेत् खादेत् नमेत् पृच्छेत् स्मरेत् पश्येत् उपविशेत् यच्छेत् क्रीडेत् गायेत्। एवं बहुवचनरूपाणि अपि अत्यन्तं सुलभानि सन्ति। एतेषां वाक्यानि कथं भवन्ति इत्यपि दर्शयामि। बालकाः पुस्तकं पठेयुः, युवकाः योगासनं कुर्युः, ते प्रतिदिनं देवालयं गच्छेयुः, ते प्रतिदिनं वस्त्रं प्रक्षालयेयुः। एतादृशानि वाक्यानि भवन्तः वदन्तु। भवती वदतु। भवन्तः प्रतिदिनं श्लोकं पठेयुः। सर्वे संस्कृतं पठेयुः। भारतीयाः संस्कृतिं रक्षेयुः। भवन्तः वृक्षयानेन आगच्छेयुः। लोके उत्तमाः जनाः भवेयुः। तरुणाः क्रीडाङ्गणे क्रीडेयुः। पुरुषाः बहिः तिष्ठेयुः। छात्राः सम्यक् पठेयुः। भवन्तः न हसेयुः। उत्तमम्। भवन्तः शिबिरम् आगच्छेयुः।
आगच्छेयुः बालकाः संस्कृतं पठेयुः उत्तमम् एवं लिङ् लकारस्य बहुवचन रूपाणि एवमेव उत्तमपुरुषस्य वाक्यानि कथं भवन्ति विधिलिङ् लकारे इति पश्यामः विधिलिङ् लकारस्य उत्तमपुरुष एकवचने एवं रूपाणि भवन्ति अहं विद्यालयं गच्छेयम् अहं सर्वदा सत्यं वदेयम् अहं कपि चेष्टां न कुर्याम् एवं रूपाणि भवन्ति उत्तमपुरुषस्य बहुवचन रूपाणि विधिलिङ् मध्ये एवं भवन्ति वयं प्रतिदिनं पठेम वयं प्रतिदिनं संस्कृतकक्ष्याम् आगच्छेम वयं प्रतिदिनं क्रीडेम एवं वाक्यानि भवन्ति एतदेव इदानीं पुनः लिखित्वा दर्शयामि पठधातोः विधिलिङ् लकारे प्रथम पुरुष एकवचने पठेत् बहुवचने पठेयुः उत्तम पुरुषे पठेयम् उत्तम पुरुष बहुवचने पठेम एवमेव लिख् धातोः लिखेत् लिखेयुः लिखेयम् लिखेम विधिलिंग लकार के रूपों में से अत्युपयुक्त 4 रूपों का विशेष परिचय अभी तक आपने प्राप्त किया। एकस्य क्रियापदस्य सर्वाणि रूपाणि एकवारं वाक्यरीत्या वदामि बालकः विद्यालयं गच्छेत् बालकाः विद्यालयं गच्छेयुः अहं विद्यालयं गच्छेयम् वयं विद्यालयं गच्छेम एवं व्यवहारार्थम अत्यंतम एतानि रूपाणि आवश्यकानि। मैं सोचती हूँ कि विधिलिंग लकार का 9 रूप कैसे होते हैं उनका प्रयोग कैसे करना यह आप अभी तक जान गए होंगे। इदानीं वयम् एकं सुभाषितं शृणुमः। यथा धेनु सहस्रेषु वत्सो विन्दति मातरम् यथा धेनु सहस्रेषु वत्सो विन्दति मातरम् तथा पूर्वकृतं कर्म तथा पूर्वकृतं कर्म कर्तारम् अनुगच्छति कर्तारम् अनुगच्छति यथा धेनु सहस्रेषु वत्सो विन्दति मातरम् तथा पूर्वकृतं कर्म कर्तारम् अनुगच्छति कर्तारम् अनुगच्छति। श्रुतस्य सुभाषितस्य अर्थः एवमस्ति धेनूनां समूहः भवति इति चिन्तयन्तु तस्मिन् समये कस्याश्चित् धेनोः वत्सः यदि तत्र समूह समीपं गच्छति स्वमाता का इति तस्य वत्सस्य भ्रमः एव न भवति कारणं मातुः परिचयं सा अवश्यं गृह्णात्येव तत्र सन्देहः एव न भवति एवमेव पूर्वजन्मनि कृतं कर्म कर्तारमेव अनुसरति अतः अस्माभिः सर्वदा उत्तमं कर्म एव करणीयम्। मनुष्य जो कर्म करता है वह अगले जन्म में भी उसका अनुसरण करता है। जैसे 1000 गायों के बीच में भी वत्स अपने माँ को जान सकता है और उसकी अनुसरण करता है वैसे ही कर्म भी मनुष्य जहाँ भी हो उसका अनुसरण करता है।
अहम इदानीम एकां कथां वदामि। पेश्वे महाराजस्य कालः। तस्य आस्थाने बहवः मन्त्रिणः आसन्। तत्र कश्चित् मन्त्री अत्यन्तं प्रसिद्धः आसीत्। यतः सः सरलं जीवनं करोति स्म, उदात्तं चिन्तयति स्म। तस्य जीवने कदापि भोगवस्तूनां विषये आसक्तिः एव न आसीत्। कदाचित् तस्य पत्नी महाराज्ञ्याः अन्तःपुरं युगादि सन्दर्भे शुभाशंसनं वक्तुं गतवती। मन्त्रिणः पत्न्याः शाटिका अल्पमूल्यस्य आसीत्। अतः राज्ञी चिन्तितवती, एतस्यै मन्त्रिणः पत्न्यै अमूल्यां शाटिकां ददामि इति। अतः सा मन्त्रिणः पत्न्यै अमूल्याः शाटिकाः दत्तवती, अमूल्यानि आभरणानि दत्तवती। तावदेव न, गमनसमये शिबिकायाः उपरि ताम् उपावेश्य प्रेषितवती। मन्त्रिणः पत्नी गृहस्य समीपम् आगतवती। मन्त्री गृहे आसीत्। द्वारम् उद्घाटितवान्। पुरतः पश्यति, काचित् आगतवती अस्ति, धनिका। पुरतः पश्यति, स्वपत्नी शिबिकायाम् अस्ति, आभरणानि धृत्वा उपविष्टवती अस्ति। झटिति मन्त्री पुनः अन्तः आगत्य द्वारं पिधाय वातायनद्वारा वदति, भोः, एषा काचित् देवी मम गृहं गृहभ्रान्त्या अत्र आगतवती, तां शीघ्रम् अन्यत्र नयन्तु इति वदति। तदा पत्नी चिन्तयति, पतिः माम् एतादृश अलङ्कारेण द्रष्टुं न इच्छति। सापि प्रतिगतवती। महाराज्ञ्याः समीपे संवृत्तं वृत्तान्तं सर्वं निवेदितवती। मम पतिः एतादृशम् आभरणम् अलङ्कारम् इत्यादिकं नैव इच्छति, सः सरलं जीवनमेव इच्छति। अतः एतत् सर्वं भवती प्रतिस्वीकरोतु इति। राज्ञी अपि तदङ्गीकरोति। मन्त्रिणः पत्नी स्वकीयां सरलां शाटिकां धृत्वा एव पादाभ्यां स्वगृहम् आगतवती। तदा मन्त्री बहिः सन्तोषेण आगत्य पत्न्याः स्वागतं कृतवान्। आगच्छतु आगच्छतु, भवत्याः आगमनात् पूर्वम् अत्र काचित् धनिका आगतवती आसीत्। अहं तु एकपत्नी व्रतस्थः, अतः तां शीघ्रं प्रेषितवान्। भवती आगतवती, आगच्छतु आगच्छतु इति पत्न्याः स्वागतं करोति। एवम् अस्माकं देशस्य मन्त्रिणः सरलं जीवनम् उदात्तं चिन्तनं च कृतवन्तः। तादृशाः आसन् इति कारणतः अस्माकं देशः समृद्धः आसीत्। कथायाः अर्थः ज्ञातः खलु? धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ यहीं पे समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।